My name is Bhaktika. My mother name is Madhavi. My father name is Kishore. My sister name is Pragnika. Now I am going to tell fourth chapter. Om Sri Paramatmane Namaha. अथ पंचमोऽध्यायः कर्मसन्न्यासयोगः श्रीभगवान् अर्जुन उवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संश्यसि यच्छ्रेय एतयोरेकं तं मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच सन्न्यासं कर्मणां कृष्ण पुनर्योगं च संश्यसि यच्छ्रेय एतयोरेकं तं मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निष्ठेय च करावुभौ तयोस्तु कर्म सन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्ये प्राप्यते स्थानं तद्योगोरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देवी नैव No, कुर्वन्न Bhavtika. Sannyasasthu Mahabaho. सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति यज्ञश्च Yoga संशय Yukta. Why are you distracted, Nana? Yoga Yukta Vishuddhatma. योगयुक्तो विशुद्धात्मा जितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वशन् प्रल्पन् विसृजन् गृह्णन् उन्मिषन् विनिशन्नपि इन्द्रियाणि इन्द्रियातेषु वर्तन्ते इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वात्मशुद्धये लिप्य सङ्गं Sangam त्यक्त्वा Tyaktva Karoti सत्यं Yaha. त्यक्त्वा लिप्यतेन स पापेन पद्मपत्रविमाम्बसा कायेन मनसा बुद्ध्वा केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देवी नैव कुर्वन्न कारयन् न त्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवृत्तते न दत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तज्ज्ञानम् येषां नाशितमात्मनः तेषां नादित्यदक्षिणानं प्रकाशयति तत्परं तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिं नाननिर्धूतकल्मषाः विद्या विनय संपन्ने ब्राह्मणे गविहस्तिनि तुञ्चैव स्वपाके च पण्डिताः समदर्शिनः ह्यैव तैर्जितः सर्गाः येषां शाम्येष्यतं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि चेष्टिताः न प्रहृष्ये प्रियं प्राप्य नो द्विजे प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्वशे स्वशक्तात्मा विन्द्यत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते स्पर्शसा भोगाः दुःखयोनये एव ते आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधाः शक्नोति हैव यत् सोढुं प्राक्शरीर विमोक्षण कामक्रोधभवं वेदं स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथा तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीण कल्मषाः छिन्नद्वैधायतात्मनः सर्वभूतहिते रताः कामक्रोध वियुक्तानां यतीनामितचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विजितात्मनां स्पर्शान् कृत्वान् बहिर्बाह्य चक्षुश्चैवान्तरे भ्रुवोः प्राणाप्राणौ समाौ कृत्वा नासाभ्यन्तरचाहिनौ यतेन्द्रियं मनो बुद्धिः मुनिर्मोक्षपरायणः विगते चाभयक्रोधः यः सदा मुक्तेव सः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु Bhoktaram ब्रह्मविद्यायां Yagnatapasam, Nana. Bhoktaram Yagnatapasam.
यज्ञतपसां सर्वलोकमहेश्वरं सहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमुच्यति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। Before test you tell very nicely, after test you panic. ఓకే, సన్యాసస్తు మహాబాహో ఆ శ్లోక ఒకటి. తర్వాత బ్రహ్మ కాయేన మనస బుద్ధ్యా నాన్న బుద్ధ్వా కాదు. స్పర్శాన్ కృత్వా ఆల్సో ప్రాణాపానౌ. ఓకే, దేర్ ఈస్ నో ఆర్ లెటర్. దేర్ ఆర్ 2-3 mistakes, but it's fine. Okay, good. Jai Guru Datta. Wait until recording stop.